विश्वगुरु श्री मध्वाचार्याणां समीपे, विश्वगुरु श्रीकृष्ण समीपे, विश्वगुरु श्री श्रीलप्रभुपादमहाभागाः अत्र आगताः इति अयं पर्यायः विश्वपर्यायः अन्वर्थकः इति वयं भावयामहे। श्रीकृष्णः सर्वदा भक्तवत्सलः। यदि भक्तानां वैभवं भवति श्रीकृष्णः सन्तुष्टः भवति। कृष्णं वन्दे जगद्गुरुं। श्रीकृष्णः जगद्गुरुः। कृष्णस्य अनुग्रहेण अन्ये जगद्गुरवः। अतः श्रीकृष्णः स्वपदवीं स्वयं भक्तश्रेष्ठस्य श्री श्रीलप्रभुपादमहाभागस्य दत्तवान् इति महान् सन्तोषः। तदर्थं कृष्णः स्वकिरीटं प्रभुपादमहाभागाय दत्तवान्।